श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 45 बाललीला। अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जाश्रवणकुतुकभाजौ चेरतुश्चारुवेगात् मृदुमृदुविहसन्तौ उन्मिषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्दव्याळगत् कङ्कणाङ्कौ मतिमहरतम् उच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाते कौतुकं वासुदेव। द्रुतगतिषु पतन्तौ उत्थितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्गैः सस्मिदं वन्द्यमानौ द्रुतमथ जननीभ्यां सानुकम्बं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च श्रुतकुजभरमङ्गे धारयन्ती भवन्तं तरलमति यशोदा स्तन्यदा धन्यधन्या कपटपशुपमध्ये मुग्धहासाङ्कुरं ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष तदनुचरणचारी धारकैः साकमारान् निलयततिषु खेलन् बालचापल्यशाली भवनशुकविडालान् वत्सकान् चानुधावन् कथमपि कृतहासैः गोपकैर्वारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातः विवशपतितनेत्राः तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहर मुहुरत्यन्दाकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवतिलोकैः अर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धम् अप्यापिबस्त्वम् मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमतिः किं देव सन्त्यज्य याज्ञां दधिघृतमहरस्त्वं चारुणा चोरणेन तव दधिघृतमोषे घोषयोषा जनानाम् अभजद हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं स मम शमयरोगान् वातगेहाधिनाथ शाखाग्रेथ विधुं विलोक्य फलमित्यम्बां च तातं मुहुः सम्प्रार्थ्याथ तदा तदीयवचसा प्रोत्क्षिप्तबाहौ त्वयि चित्रं देव शशीसते करमगात् किं ब्रूमहे सम्पतः ज्योतिर्मण्डलपूरिताखिलवपुः प्रागाविराड्रूपताम्
किं किं बतेदमिति सम्भ्रमभाजमेनं ब्रह्मार्णवेक्षणममुं परिमज्यतातं मायां पुनस्तनयमोहमयीं वितन्वन् आनन्दचिन्मय जगन्मय पाहि रोगात्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।